अद्यतन सुप्रभातश्लोकः। अश्ववाहनमनन्दशायि नगशायि नन्दनवरं प्रभुं रुद्रभक्तनृपराजशेखरसुतं नमामि शबरीश्वरम्। सुप्रभातमधुनास्तु सुन्दरशुभप्रदं तव सुहृद्वर सोमपुत्रपरिशोभितं भवतु ते दिनं सुखविदायकम्। अयं श्लोकः मुम्बैनिवासिना पण्डितवरेण्येन विद्वद्वाचस्पतिना डॉक्टर् पी सुरेन्द्रन् महोदयेन विरचितः। अद्य बुधवासरः एव इत्यस्मात् कविः वाजिवाहनं हरिहरपुत्रं प्रभुं परमेश्वरभक्तराजराजशेखरपुत्रं शबरिगिरिवासिनं तं भूतनाथं नमस्कृत्य सर्वसुहृद्वरेभ्यः मनोहरं मङ्गलप्रदं सुप्रभातं सुखप्रदं बुधशोभितं सुदिनं च आशंसते। अयं श्लोकः कविना कुसुममञ्जर्यामेव विरचितः। धन्यवादः।